श्री गुरुभ्यो नमः। वंदे वेदांत देशिकं श्री भूस्तुतौ षष्ठ श्लोकः। अत्र प्रथम पादद्वयेन देव्याः नाम संकीर्तनं कृत्वा तदग्रे पादद्वयेन अर्थात् तृतीय चतुर्थ पादयोः एतादृश नामानि तव प्रभावं प्रकाशयन्ति इति वक्तिकविः। भारतीय संप्रदाये प्रत्येकं नाम्नः कश्चन विशेषार्थः, तदुच्चारणे किञ्चित् पुण्यफलम् इति ऐतिह्यम्। एवमत्र विविधनामभिः संकीर्तनं यदा क्रियते तन्नाम्ना तस्याः अत्र भूदेव्याः विशेषगुणः कश्चन अथवा स्वभावो वा प्रवृत्तिर्वा अभिरुचिर्वा प्रकटीभवति श्रोतुः। आदौ श्लोकं शृणुमः। सर्वं सह्येत्यवनिरित्य चलेति मातः, विश्वं भरेति विपुलेति वसुंधरेति, अन्यानि चान्य विमुखान्यभिधान वृत्या नामान्यमूनि कथयन्ति तवानुभावम्। अन्वयक्रमे पदविभागः हे मातः, सर्वं सहा इति, अवनिः इति, अचला इति, विश्वंभरा इति, विपुला इति, वसुंधरा इति, अन्य विमुखानि अमूनि अन्यानि नामानि, अभिधावृत्या तव अनुभावं कथयन्ति। प्रतिपदार्थः हे मातः, सर्वं सहा, सर्वं सकलं सहते, अस्माकं सर्वविधान् अपराधान् सहते, न क्रुद्धा भवति कदापि। अतः अत्र मातः इति सम्बोधनं सुष्ठु सङ्गच्छते। अवनिः अवरक्षणे इत्यस्मात् धातोः अवति इति रूपम्, अवनिः अवति इति अवनिः। भगवतः कोपात् अस्मान् रक्षति इति वा। अचला न चलति, अत्र भौतिकचलनं न विवक्षितं, यतोहि गच्छति इति गोः इत्यपि भूमेः अपरं नाम, सूर्यं परितः निरन्तरतया परिभ्रमति इत्यनेन। किञ्च अत्र अचला इति शब्देन अत्यन्तक्षोभिता, व्रणिता, परिपीडिता सत्यपि न विचलिता भवति, सुदृढतया तिष्ठति इत्यर्थः। विश्वंभरा, विश्वं बिभर्ति, भारं वहति विश्वस्य इति। विपुला, सुविशाला, विस्तीर्णा इति। वसुंधरा, वसुं धरति, धनं संपत्तिं वा धरति इति। इति इत्येवं रीत्या अन्यविमुखानि, अन्येभ्यो अघटकानि, एतानि सर्वाणि अपि नामानि अन्यस्य कस्यापि अथवा अन्यायाः कस्याः अपि न भवितुमर्हन्ति इति। अमूनि, एतानि नामानि अभिधेयानि अभिधानवृत्त्या तत्तदर्थेषु सङ्गच्छन्तः, तव अनुभावं, तव महिमानं, प्रभावं वा कथयन्ति, प्रकटयन्ति। तात्पर्यम् अत्र अर्थस्तु अतीव सुलभ एव। हे मातः, सर्वं सहा, अवनिः, अचला, विश्वंभरा, विपुला, वसुंधरा इति नामानि यानि सन्ति तव, तानि केवलं भवत्या एव भवितुम् अर्हन्ति, न कस्यापि अन्यस्य नाम अभिधानवृत्त्या अमुनि नामानि न भवितुम् अर्हन्ति। एतानि नामान्येव तव महिमानं स्वयं कथयन्ति इति अत्र तात्पर्यम्। अत्र प्रसङ्गवशात् अभिधानवृत्तिः के इति ज्ञातव्या। शाब्दबोधः इति किञ्चित् शास्त्रं, तत्र एकस्य शब्दस्य बोधः श्रोतुः कथं भवति इति प्रक्रिया वर्ण्यते। अस्यैव परिभाषया वृत्तिः इति व्यवहारः। एषा च वृत्तिः मुख्यतया त्रिविधे इति उच्यते, अभिधावृत्तिः, लक्षणावृत्तिः, व्यञ्जनावृत्तिश्च इति। अभिधावृत्तौ शब्दस्य, वाक्यस्य वा यो अर्थः सामान्यतया भवति स एव अर्थः साक्षात् गृह्यते। तद् अवयवबलात् यः अर्थः सिद्ध्यति स एव अर्थः गृह्यते। उदाहरणत्वेन अत्रैव श्लोके सर्वं सहा इति शब्देन तच्छब्दस्य साधारणो अर्थः अथवा त
तच्छब्दस्य अवयवार्था सर्वं सहते इति तस्मिन्नेव अर्थे गृह्यते। सहते इति एवञ्च सर्वमिति भागद्वयम् अस्य शब्दस्य। अनयोः शब्दयोः यो अर्थः स एव अर्थः गृह्यते। सा सर्वं सहते अत एव सर्वं सहयति तस्याः नाम समजनि। एवमेव अवनिः अचला विश्वम्भरा विपुला सुन्दरा इत्यादि नामसु यो अवयवार्थः स एव पदस्य अर्थत्वेन स्वीक्रियते। एकया रीत्या सा सार्थकनामधेया इत्यत्र विवक्षा। अत्र अन्यवृत्तीनां वैलक्षण्यं जानीमश्चेत् अस्याः अभिधावृत्तेः भावः बुध्यते। अत एव लक्षणावृत्तौ तावत् शब्दावयवभिन्नार्थः गृह्यते। यथा अयं रणसिंहः इत्यस्मिन् वाक्ये रणसिंह इति शब्दद्वयं। रणः सिंहः इत्यनयोः शब्दयोः यो अर्थः सार्थः तयोः समुदायस्य अर्थात् रणसिंहः इति शब्दस्य न भवति। नरः कदापि सिंहः भवितुं नार्हति। किञ्च लक्षणया वृत्त्या रणे सिंहवत् इत्यर्थः बुद्धो भवति। एवमेव व्यञ्जनावृत्तौ तु यद्यपि शब्दः अथवा वाक्यं वा समानं चेदपि श्रोतुः सन्दर्भानुरोधेन तदर्थः भिद्यते। उदाहरणरूपेण समयः प्रातः नववादनम् इति वाक्यं। तत्र नववादनमिति यो समयः उक्तः, यदि श्रोता कश्चन उद्योगी यस्य कार्यालयगमनसमयः अष्टवादनं तर्हि अस्य वाक्यस्य अर्थः तस्मै विलम्बः जातः इति भवेत्। तत्रैव यदि श्रोता कश्चन छात्रः यस्य विरामोऽस्ति तर्हि तस्मै इतोपि समयोऽस्ति बहिर्गमनाय इति भासेत। यदि श्रोता कश्चन यात्री तर्हि नववादने आगम्यमाणाय यानाय प्रतीक्षते, तस्मै तु अधुना यानमागच्छति इति अर्थो भवेत्। एवम् एतासु वृत्तीषु भवत्याः नामानि अभिधावृत्त्या एव भवन्ति इत्यर्थः सूचितः कविना। सप्तमः श्लोकः, तस्य अर्थः अग्रिमे भागे वर्ण्यते। निगमान्तमहादेशिकाय नमः। सर्वं सहेत्यवनिरित्य चलेति मातः, विश्वं भरेति विपुलेति वसुन्धरेति, अन्यानि चा